भगवते वासुदेवाय गीतामाहात्म्यम् गीताशास्त्रमिदं पुण्यं य पठेत् प्रयत पुमान् विष्णोपदमवाप्नोति भयशोकादिवर्जित गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि च पुंसां जलस्नानं दिने दिने सकृद्गीताम् फसि संसारमलनाशनम् गीतासु गीता कर्तव्या किमन्यै शास्त्रविस्तरै या स्वयं पद्मनाभस्य मुखपद्मात् विनिसृतं भारतामृतसर्वस्वं विष्णोर्वत्राद्विनिसृतं गीता गङ्गोदगम् पीत्वा पुनर्जन्मन विद्यते एकं शास्त्रम् देवकी पुत्रगीतमेको देवो देवकी पुत्र एव एको मन्द्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा नमो भगवते वासुदेवाय